கேக்குறதா? श्रूयते वा? இப்ப கேக்குது சுவாமி. निष्फलं कंठचोटजनकं, कंठचोटं नाम केवलं वृथा भाषणं कुर्वन्ति एते तार्किकाः। किं तत्र नैयायिकानां मते प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति चत्वारि प्रमाणानि अङ्गीकृतानि। प्रत्यक्षं न पुनाति, चक्षुरादि इन्द्रियजन्यं प्रमाणं न पुनाति, पवित्रतां करोति। एवं परमाणुः जगत्कारणम् इति वदन्ति। अतः परमाणु समुदायः पापं न निवारयति। एवं व्याप्तिः न, व्याप्तिः इति नैयायिकानाम् एकः तत्र विषयः वर्तते, महान् विषयः। तादृश व्याप्तिः क न रक्षति। अनन्तरं नैव पात्यनुमितिः, अनुमितिरपि न पाति, न पक्षता। न न न पक्षता रक्षति, पक्षतापि न रक्षति। अतः न्यायशास्त्र अध्ययनं व्यर्थम् इति अस्मिन् श्लोके कविः कथयति। कर्म ब्रह्म विचारणां विजगतो भोगापवर्गप्रदां घोषं कर्षण कण्ठशोषफलकं कुर्वन्त्यमी तार्किकाः। प्रत्यक्षं न पुनाति नापहरते पापानि विमुच्यत, व्याप्तिर्नावति दैव पात्यनुमितिः नोपक्षता रक्षति। अस्मिन् श्लोके तत्र पुनाति, अपहरते, नावति, न पाति, न रक्षति इत्यादि बहूनां क्रियापदानां प्रयोगः कविना कृतो वर्तते। अयं श्लोकः अवगतो वा? हलो, तार्किकाणां नैयायिकाणां पक्षता न न रक्षति यतः न रक्षति, पक्षता न रक्षति। पक्षता इति एकः महान् विचारः नैयायिकानां विषये वर्तते, तद् न रक्षति इत्यर्थः। अनन्तरं हेतुः किञ्च विशिष्टधीरनुविधिः न ज्ञानयुग्मं मरुत् त्वाचो नेति न मोहवादमुखर नैयायिकाश्चेद्भुताः मेषस्याण्डं यत्फलं बलिभुजो दन्ताक्यन्त्यस्तदेत्येवं सन्ततचिन्तनैः श्रमजुषः नश्चुः कथं पण्डिताः। स्वामिन्, नैयायिकानां मते किमस्ति इत्युक्ते, किम् अनिमितिः इति तत्र नैयायिकानां मते एकः वर्तते। अनुमितिर्नाम कः? पर्वतः, वह्निमान् इत्याकारक अनिमितिः। तत्र अनिमितौ विशिष्टदीः हेतुः। विशिष्टदीः नाम परामर्शज्ञानम् इत्यर्थः। विशिष्टदीः नाम परामर्शज्ञानं हेतुः इति नैयायिकाः वदन्ति। तत्र एका प्रक्रिया वर्तते, तां प्रक्रियां कथयामि। प्रथमं व्याप्तिज्ञानम्, अनन्तरं पक्षधर्मता ज्ञानम्, अनन्तरं परामर्शः, अनन्तरम् अनुमितिः इति न्यायायिकानां मते अनुमान निरूपणे एका प्रक्रिया वर्तते। तादृश अनुमित विशिष्टति हेतुः ज्ञानयुग्मं न। ज्ञानयुग्मं नाम किं? वह्निव्याप्यो धूमः, धूमवान् पर्वतः इत्यादि ज्ञानद्वयं न हेतुः, ज्ञानद्वयं तत्र न कारणम् इति केचन वदन्ति। अस्तु। अनन्तरं मरुत् वायुः अस्ति खलु, त्वगिन्द्रियग्राह्यः न भवति। वायुः रूपरहितः, स्पर्शवान् वायुः इत्यादिकं नैयायिकाश्चेत् बुधाः एवं रूपेण शब्दं कुर्वन्ति। वायुः स्वर्शर इत्यादि रूपेण ते कुर्वन्ति। नैयायिकाः बुधाः पण्डिताः भवन्ति। अनन्तरं किं कुर्वन्ति? मेषः वर्तते खलु, मेषः इति एकः प्राणिविशेषः। तस्य अण्डम् इत्युक्ते तस्य यद् यज्ञ इति उच्यते, तद् कति फलम् अस्ति, कति किलो वर्तते इत्यादि रूपेण तुलाप्रमाणं कुर्वन्ति। एकं वा द्वयं वा इति। एवं बलिभुजः काकः अस्ति, काके कति दन्ताः वर्तन्ते,
इत्यादि रूपेण वृथा भाषणं कुर्वन्ति नैयायिकाः भवन्ति। एवं सन्ततचिन्तनैः सर्वदा एवमेव चिन्तयन्तः श्रमजुषः जनाः भवन्ति। कथं एतेषां विचारणं कथं वयं कर्तुं प्रभवामः इति नैयायिकाः स्वीयखेदं प्रकटयति। अनन्तरं विशिष्य चैतस्य शुष्कतार्किकस्य रीतिर्विवेकिनाम् उपहासः स्यात्। शुष्कतर्कम् इत्युच्यते। शुष्कतर्कं नाम निष्फलतर्कं। तत्र रीतिविवेकादीनां सांख्याः इत्यादयः ये भवन्ति तेषां तावत् उपहासः परिहासं कुर्वन्ति। केवलं तत्र पेकः इव रटन्ति एते नैयायिकाः। अतः किमर्थम् एतेषां शास्त्रम् अस्माभिः अध्ययनं कर्तव्यम् इति उपहासं कुर्वन्ति। कथम् इत्युक्ते एकं श्लोकं वदति, तत् श्लोकं पठामि। न चिग्रत्याम्नायं पृषति न तदङ्गान्यपि सकृत् पुराणं नाधीते न गणयति किञ्च स्मृतिगणं वदन् शुष्कं तर्कं परपरिभवार्थोक्तिभिरसौ नयत्यायुः सर्वं निहित परलोकार्थ यतनः। अयं श्लोकः किं कथयति इत्युक्ते निहित परलोकार्थ यतनः। नाम एते तार्किकाः किं कुर्वन्ति, आम्नायम्, आम्नायो नाम वेदः इत्यर्थः। श्रुतिश्री वेद आम्नायः इति अमरकोशः। अतः वेदं न चिकृति न अभ्यासं कुर्वन्ति। अस्तु, वेदस्य अङ्गानि, वेदस्यानि अङ्गानि शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्य गुरुमनीषिणः यद्वर्तते तदपि असौ न पठन्ति। अस्तु, किमु वारं वारं न स्पृशति न अधीते, पुराणं नाधीते। वैष्णवादि पुराणानि यानि 18 पुराणानि वर्तन्ते तानपि न पठन्ति। न भवतु, किञ्च स्मृतिगणं न गणयति। मन्वादि स्मृतीनां समुदायो यद् वर्तते तदपि न मानयन्ति। अस्तु, किं कुर्वन्ति, परलोकार्थं स्वर्गादि प्राप्य यतनमपि न कुर्वन्ति। परिभव पराभवः प्रयोजनं विना ते शुष्कं तर्कम् उपयुज्य आयुः नयति। तेषां जीवनं सर्वं शुष्कतर्केणैव कालं यापयन्ति। अतः निहित परलोकार्थयतनः सर्वमायुः जीवितकालं सर्वं शुष्कतर्के एव यापयन्ति एते नैयायिकाः इति अस्मिन् श्लोके उक्तमस्ति। एतावत् पर्यन्तमस्तु वा? श्वः पश्यामः। धन्योऽस्मि स्वामी। श्वः पश्यामः। श्रुतं वा मेडम्? जनार्दन स्वामी।